ॐ नमो भगवते वासुदेवाय नमः। ॐ विश्वं विष्णु वषट्कारो भूतभव्यभवत प्रभु भूतकृतभूतभृतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्यय पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशव पुरुषोत्तमः सर्वः शर्वः शिवस्थाणुभूतादिनिधि अव्ययः संभवो भावनो भर्ता प्रभव प्रभु ईश्वरः स्वयंभू शम्भुवादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरोत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतरदनः प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परः ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतीयात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादि अच्युतः वृषाकपि अमेयात्मा सर्वयोगविनिसृतः वसुं वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुविश्वयोनिः श्रुतिश्रवाः अमृतः शाश्वतस्थाणु वरारोहो महातपाः सर्वगः सर्वविद्भानुविश्वकसेनो जनार्दनः वेदो वेदविद् अव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्दंत्र चतुर्भुज प्राजिष्णुभोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्ह शुचि उपेन्द्रो वामनः प्रांशु अमोघः शुचिर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेत्यो वैत्य सदा योगी वीरः माधनो मधुः अति इन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महादुतिः अनिर्देश वपुः श्रीमान् मेयात्मा महादृभिक महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः मरीचि दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सनधाता सन्धिमान् स्थिरः
अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिहा गुरुः गुरुतमो धामः सत्य सत्यपराक्रमः निमिषो अनिमिषः सृग्विवाचस्पति उदारधिः अग्रणी ग्रामणि श्रीमान् न्यायो मेता सनीवरः सदसमाथा विष्णु सहस्रश्वसः सदता आवणतनो निफृट्टात्मा संदुतः समकमर्दमः ग्रह समगर्कब्धुवहिनी ननयो करणीवरः सत्यसादः को जन्न को विश्वदो विश्वभ विपः सत्तात्ता सदुदः सागुगोहनो नारायणो नरः अजंक्यमो अप्रमीयात् विशिष्टः शिष्टभिक्षुचिः सिद्धापः सिद्धसङ्कल्पः सत्कृतः सिद्धसोदरः विषाही विषभो विष्म विषपद्मा विशोदरः वर्धनो वर्धवो विश्च विविक्तः शुचिसावरः सुमुजो गुणपुरो वाणी महीन्द्रो विसुपर्वसः वैतरो बोधिहकरो भाष्यत विश्वाप्रकाशनः जिते जो ज्योतिगणा प्रदाशिरात्मा प्रजाभृगः मित्मस्पष्टाक्षरो मन्तजन्दांशु आस्पर्गतिर् अमृतांशेप्नवखानुः शशनिन्द सुरेशरुः वंशपं जमतः सैतः सत्यदार्ढपराकरः कामः कामकृतकान्तः कामकामप्रद प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहो महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकतारणतारशूरः शौरिजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतु दामोदरः सहः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः पररद्विपरमस्पुष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरजो मार्गो नेयो नयो अनयः वीरशक्तिमतां श्रेष्ठधर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रमाणं बीजम व्ययम् अर्थो अनर्थो महाकोशो महाभोगो
महाधनः अनिर्विण्णस्थविष्ठो अभूधर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः श्यामः समीहनः यज्ञ इज्यो महेजश्चक्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञानामुत्तमम् सुरतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुबधर्मकृद धर्मी सदसत्क्षरम् अक्षरम् अजिज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभुदगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरुजितपुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्ह साततां पतिः जीओ विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदतिशयो अन्तकः अजो महार्ह स्वाभाव्योजिदनित्यः अमावनः आनन्दो नङ्गनो नन्दसिद्धिर्मातरित्तपः महेशः कतिराचार्यः तुदज्ञो नेपीपतिः त्रिकभस्थिदशाप्यक्षो नः शन्दः कन्दतग महावराह गोविन्दः सुषेणुः करकं गदिः दुह्योतं धेनो गहनः धुक्तिश्चक्रगदाभर वेधासाङ्गाजितः कृष्णोखरः संखर्षरो अच्छतः वरुणो वारुणो वक्षः पुष्करो शूनो हामनाः जगवान भगहानन्दी वरमोहिनी हनायकः आदित्यो ज्योतिरादित्यः सुविष्णु दवसपकुमो चुडन्बा खड्तपरशुरुजारं खबर परुगा दुगुस्तुक् सर्वदिग्गजासो वाचस्पतिप्रियानिजा ध्यक्ति सामा सामदः सामनिरुहानिङ्घेष्य चन्ति शक्रो संन्यासपृच्छम शान्तो निष्भवशान्तः पराहिनमः शुभाङ्गशान्तिदः सृष्टा कुमुद कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत् श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतावरः श्रीदश्रीश श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वतः चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमितविक्रमः कालनेमिनिः वीरशौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिः हरिः कामदेव कामपाल कामीकान्त कृतागमः अनिर्देश वपुर्विष्णुवीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मपत् ब्रह्म ब्रह्म ब्रह्म
विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्ञो महायज्ञो महाहविः स्तवव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सकृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठसन्निवाससुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अथा पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति अमूर्तिमान अनेकमूर्तिरव्यक्तशतमूर्ति शताननः एकोनैकसवः किं यततत पद्मनुत्तमम् लोकबन्धु लोकनाथो माधलो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वराङ्ग चन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधर सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुश्चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेददिदेकपात समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवसुन्दरः सुन्दो रत्ननाभ सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सरहद्जयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारदो महागर्तो महाभूतो महानिदः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोत्तननः तन्ददंशो मरुकवपुः सर्वज्ञः सर्वतोमुखः सुरभः सुवरतसिद्धः शक्तिजिज्जप्तुकाभनः न्यग्रगो गुन्धरो अश्वत्थ चानुराङ्गनिशोधनः सहस्रार्चि सद्गजिः सत्तेधा सत्पवाहनः ब्रह्मूर्तिरनघो अजिन्त्योदय क्रुद्धयनाशनः अनुप्रहकतुशस्तुनो बुरंधिनमिर्गुणो बह यत्रुतः स्वत्रुतः स्वासः ताकं वंशवर्धनः मारभक्कथितो याति योगीश सर्वकामनः वाशमः शमनः श्यामः सुपुर्मोदायुगाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः
सत्त्ववान् सात्विक सत्य सत्यधर्मपरायणः अभिप्राय प्रियर्हो अर्ह प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुत भुग विभुः रविर्विरोचन सूर्य सवितारविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकधिष्ठानमभूतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृतः स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोत्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्यु भयापहः चतुरशिरो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदः प्रणवः पणः प्रमाणं प्राणनिलय प्राणभूत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्ताडः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृतः यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभिन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमहति वनमालि गदी शारङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णु वासुदेवो अभिरक्ष